श्रीमान् वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि श्री विष्णु चित्त कुलनंदन कल्पवल्लीं श्रीरंगराज हरिचंदन योगदृश्यां साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्य शरणशरणं प्रपद्ये श्री विष्णु चित्त कुलनंदन कल्पवल्लीं श्रीरंगराज हरिचंदन योगदृश्यां साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्य शरणशरणं प्रपद्ये वैदेशिकश्रुतिगिरामपि भूयसीनां वर्णेषु माति महिमान हिमादृशान्ते इत्थं विदन्तमपि मां सहसैव गोदे मौनद्रुहो मुखरजन्ति गुणास्त्वदीयाः त्वत्प्रेयसश्रवणयोरमृतायमानां तुल्यां त्वदीयमणिनूपुरसिञ्जितानां गोदे त्वमेव जननि त्वदभीष्टवार्हां वाचं प्रसन्नमधुरां मम संविधेहि कृष्णान्वयेन दधतीं यमुनानुभावं तीर्थैर्यथावदवगाह्य सरस्वतीं ते गोदे विकस्वरधियां भवती कटाक्षात् वाच स्फुरन्ति मकरन्दमुचः कवीनाम् अस्मादृशामपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयते यदसौ मुकुन्दः तन्निश्चितं नियमितस्तव मौलिदाम्ना तन्त्री निनादमधुरैश्च गिरां निगुम्भैः शोणाधरेऽपि कुचयोरपि तुङ्गभद्रा वाचां प्रवाह निवहेऽपि सरस्वती त्वम् अप्राकृतैरपि रसैर्विरजा स्वभावात् गोदापि देवि कमितुर्ननु नर्मदासी वल्मीकथश्रवणतो वसुधात्मनस्ते जातो बभूव समुनिः कविसार्वभौमः गोदे किमद्भुतमिदं यदमी स्वदन्ते वक्त्रारविन्दमकरन्दनिभाः प्रबन्धाः भोक्तुं तव प्रियतमं भवतीव गोदे भक्तिं निजां प्रणयभावनया गृणन्तः उच्चावचैर्विरहसङ्गमजैरुदन्तैः शृङ्गारयन्ति हृदयङ्गुरवस्त्वदीयाः मातः समुत्थितवतीमधिविष्णुचित्तं विश्वोपजीव्यमृतं वचसादुहानां तापच्छिदं हिमरुचेरिव मूर्तिमन्यां सन्तः पयोधिदुहितुः सहजां विदुस्त्वां तातस्तु ते मधुभिदस्तु तिलेशवश्यात् कर्णामृतैस्तुतिशतैरनवाप्तपूर्वं त्वन्मौलिगन्धसुभगामुपहृत्यमालां लेभे महत्तरपदानुगुणं प्रसादम् दिक्दक्षिणापि परिपक्त्रिमपुण्यलभ्यात् सर्वोत्तरा भवति देवि तपावतारात् यत्रैव रङ्गपतिना बहुमानपूर्वं निद्राळुनापि नियतं निहिताः कटाक्षाः प्रायेण देवि भवति व्यपदेशयोगात् गोदावरी जगदिदं पयसा पुनीते यस्यां समेत्य समयेषु चिरं निवासात् भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः नागेशयस्सु तनुपक्षिरथः कथन्ते जातस्वयंवरपतिः पुरुषः पुराणः एवंविधाः समुचितं प्रणयं भवत्याः सन्दर्शयन्ति परिहासगिरःसखीनां त्वद्भुक्तमाल्यसुरभीकृतचारुमौलेः हित्वा भुजान्तरगतामपि वै जयन्तीं
पत्युस्तवेश्वरिमिथ प्रतिघातलोलाः बर्हातपत्ररुचिमारचयन्ति भृङ्गाः आमोदवत्यपि सदा हृदयङ्गमापि रागान्वितापि ललितापि गुणोत्तरापि मौळिस्रजा तव मुकुन्दकिरीटभाजा गोदे भवत्यधरिता खलु वै जयन्ती त्वन्मौळिदामनि विभो शिरसा गृहीते स्वच्छन्दकल्पितसपीतिरसप्रमोदाः मञ्जुस्वना मधुलिहो विदधुस्वयन्ते स्वाजं वरं कमपि मङ्गलतूर्यघोषम् विश्वायमानरजसा कमलेन नाभौ वक्षस्थले च कमलास्तनचन्दनेन आमोदितोऽपि निगमैर्विभुरङ्घ्रियुग्मे धत्तेन तेन शिरसा तव मौळिमालाम् चूडापदेन परिगृह्य तवोत्तरीयं मालामपि त्वदळकैरधिवास्य दत्ताम् राजेण रङ्गपतिरेष बिभर्ति गोदे सौभाग्यसम्पदभिषेकमहाधिकारं तुङ्गैरकृत्रिमगिरस्वयमुत्तमाङ्गैः यं सर्वगन्ध इति सादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः सोऽपि त्वदीयकुटिलाळकवासिताभिः धन्ये समस्तजगतां पितुरुत्तमाङ्गे त्वन्मौळिमाल्यभरसम्भरणेन भूयः इन्दीवरस्रजमिवा दधति त्वदीयान्याकेकराणि बहुमानविलोकितानि रङ्गेश्वरस्य तव च प्रणजानुबन्धात् अन्योन्यमाल्यपरिवृत्तिमभिष्टुवन्तः वाचालयन्ति वसुधेरसिकास्त्रिलोकीं न्यूनाधिकत्वसमताविषयैर्विवादैः दूर्वादळप्रतिमया तव देहकान्त्या गोरोचनारुचिरया च रुचेन्दिरायाः आसीदनुज्जितशिखावळकण्ठशोभम् माङ्गल्यदं प्रणमतां मधुवैरिगात्रम् अर्च्यं समर्च्य नियमैर्निगमप्रसूनैः नाथं त्वया कमलया च समे जिवांसं मातश्चिरं निरविशन्निजमाधिराज्यं मान्यामनुप्रभृतयोऽपि महीक्षितस्ते आर्द्रापराधिनिजनेऽप्यभिरक्षणार्थं रङ्गेश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवती यदि तत्र नासीत् प्राजेण देवि वदनं परिवर्तितं स्यात् गोदे गुणैरपनयन् प्रणतापराधान् भ्रूक्षेप एव तव भोगरसानुकूलः कर्मानुबन्धिफलदानरतस्य भर्तुः स्वातन्त्र्यदुर्व्यसनमर्मभिदानिदानम् रङ्गे तटिग्गुणवतो रमयैव गोदे कृष्णाम्बुदस्य घटितां कृपया सुवृष्ट्या दौर्गत्य दुर्विषविनाशसुधानदीन् त्वां सन्तः प्रपद्य शमयन्त्यचिरेण तापान् जातापराधमपि मामनुकम्प्य गोदे गोत्री यदि त्वमसि युक्तमिदं भवत्याः वात्सल्यनिर्भरतया जननी कुमारं स्तन्येन वर्धयति दष्टपजोधरापि शतमखमणिनीलाचारुकल्हारहस्ता स्तनभरणमिताङ्गी सान्द्रवात्सल्यसिन्धुः अळकविनिहिताभिस्रग्भिराकृष्टनाथा विलसतु हृदि गोदा विष्णुचित्तात्मजानः शतमखमणिनीलाचारुकल्हारहस्ता स्तनभरणमिताङ्गी सान्द्रवात्सल्यसिन्धुः अळकविनिहिताभिस्रग्भिराकृष्टनाथा विलसतु हृदि गोदा विष्णुचित्तात्मजानः इति विकसितभक्तेरुत्थितां वेङ्कटेशात् बहुगुणरमणीयां वक्ति गोदास्तुतिम्यः
सभवति बहुमान्य श्रीमतो रंगभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् इति विकसितभक्तेरुत्थितां वेङ्कटेशात् बहुगुणरमणीयां वक्ति गोदास्तुतिम्यः सभवति बहुमान्य श्रीमतो रंगभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः इति श्रीगोदास्तुतिः समाप्ता।